अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। रामे यस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि वृन्दावनविहारन्तं श्रीकृष्णं हृदि चिन्तये। वर्णिवेषरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। ब्रह्मसूत्रभाष्यरत्ने चतुर्थाध्यायस्य द्वितीयपादस्य अष्टमम् अधिकरणं रश्म्यधिकरणं रश्म्यनुसारी निशि नेति चेन्न सम्बन्धस्य यावद्देहभावित्वात् दर्शयति च अतश्चायनेपि दक्षिणे योगिनः प्रतिस्मर्यते स्मार्ते चैते इति सूत्रचतुष्टयात्मकम् इदम् अस्य द्वितीयस्य पादस्य अन्तिमम् अधिकरणम्। तदादौ अस्य अधिकरणस्य पारायणं पूर्वत्र साधकस्य हृदयगतनारायणानुगृहीतस्य मूर्धन्यनाड्या निर्गमः उक्तः। निर्गतस्य तदूर्ध्वगमनं निशिदिवा चेत्युभयत्र सम्भवति न वेति संशयः। किन्तावत् प्राप्तं यत्तैतदस्माच्छरीरादुत्क्रामत्यथैते अथैतैरेव रश्मिभिरूर्ध्वमुपाक्रमते इति समुत्क्रान्तस्य भानुरश्मिसम्बन्धेनोर्ध्वदेशाक्रमणावगम्यते। ऊर्ध्वदेशाक्रमणमवगम्यते। रश्मिसम्बन्धस्तु दिवैव सम्भवति न तु रात्राविति प्राप्ते ब्रूमः। उत्क्रान्तो विद्वान् रश्मिसम्बन्धादेवोर्ध्वं गच्छतीति सत्यं तत्तु दिवा च रात्रौ च सम्भवति। निदाघेषूष्मदर्शनेन हेतुना दूरगतस्य ब्रह्माण्डस्थस्य सूर्यस्य निश्यपि रश्मि सत्वात् हेमन्तादौ तु हिमाभिभवाद्दुर्दिन इवोष्मानुपलम्भः। तस्माद्दिवा च रात्रौ च रश्म्यनुसारी गच्छत्यूर्ध्वम् इति निर्णयः। निशिनेति चेन्न सम्बन्धस्य यावद्देहभावित्वाद्दर्शयति च। निशिमृतस्यापि विदुषो रश्मिसम्बन्धेन ब्रह्मप्राप्तिरभीता सा न सम्भवति। दिवा च शुक्लपक्षश्च उत्तरायणमेव च मुमूर्षूणां प्रशस्तानि विपरीतं तु गर्हितम्। मुमूर्षतां प्रशस्तानि विपरीतं तु गर्हितम् इति निशामरणनिन्दनादिव निन्दनादिति चेन्न संसारबन्धस्य यावद्विद्या न स्यात् तावद्भावित्वाद्विद्यया प्रारब्धेतरेषु बन्धहेतुषु कर्मसु नाशितेष्वनुवर्तमानस्य प्रारब्धसम्बन्धस्यापि यावद्देहभावित्वात् यावच्चरमदेहावसानं तावद्भावित्वात् चरमदेहावसाने प्रारब्धेऽपि नष्टे सति ब्रह्मप्राप्तौ पुनर्विघ्नहेत्वभावात्। तथा च दर्शयति श्रुतिः तस्य तावदेव चिरं यावन्न विमोक्ष्ये अथ सम्पत्स्ये इति निषादिनिन्दात् निषादिनिन्दात् वितराज्ञपरुषविद्विषया। अतः निश्यपि मृतस्य विदुषो ब्रह्मप्राप्तौ न विरोधः।
अतश्चायनेऽपि दक्षिणे अत बन्धहेत्वभावादेव दक्षिणायने मृतस्यापि विदुषो ब्रह्मप्राप्तिरस्त्येव योगिनः प्रतिस्मर्यते स्मार्ते चैते ननु विदुषः एव मुमुरुषून् प्रति पुनरावृत्तिहेतुत्वेन कालविशेषः स्मर्यते यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतऋषभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्टः षण्मासा दक्षिणायनं तत्र चान्द्रमसञ्ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः तस्मात् अविद्वद्विषया निशा दक्षिणायनादिनिन्देति यदुक्तं तदयुक्तमिति शङ्क्यते चेत् तत्रोत्तरयति किमिति विदुषाम् अर्चिरादिगतिः तद्विपरीतान्येषामिति योगिनो योगयुक्तान् प्रति योगाङ्गतया प्रतिदिनं स्मार्ते स्मृतिविषयभूते स्मर्तव्ये देवयानपितृयाणाख्येयेते गति इति स्मर्यते यत्र काले त्वनावृत्तिमित्यादिना न तु विदुषः प्रतिमरणकालविशेषः स्मर्यते नैते श्रुती पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भव अर्जुन इति उपसंहारात् अग्निर्ज्योतिर्धूमो रात्रि इति श्लोकयोः देवयानपितृयानगतिप्रत्यभिज्ञानाच्च यत्र काले त्विति कालशब्दस्तु आतिवाहिकगणस्य कालाभिमानि देवतानां च स्थानभूमार्गोपलक्षकः अतः सर्वथा विदुषां ब्रह्मप्राप्तौ निशा दक्षिणायन कृष्णपक्षनिषेधो नास्त्येव यदा देहापगमः तदानीमेव तत्प्राप्तिरिति सिद्धम् इति द्वितीयः पादः। पूर्वत्र अधिकरणेषु तदेकोऽधिकरणम् इत्येतावत्पर्यन्तेष्वपि सर्वत्रापि साधकस्य गतिः अभिहिता। विशेषतः साधकस्य गतिः मूर्धन्यनाड्या भवति इत्यप्यभिहिता। तदपि परमपुरुषस्य अन्तर्यामिरूपेण विराजमानस्य परिपूर्णस्य तस्य पूर्णपुरुषोत्तमस्य अनुग्रहात् स एव अत्र अन्तर्यामिरूपेण विराजमानः सन् येनम् अनुगृह्णाति मार्गोपदेशञ्च करोति एवञ्च एषः जीवः मूर्धन्यनाड्या एव यथा निर्गच्छेत् तथा अनुगृह्णाति। अतः अन्तर्यामिरूपेण विराजमानस्य तस्य परमपुरुषस्य अनुग्रहादेव मूर्धन्यनाड्या अपि निष्क्रामति। एवं विद्वत्पुरुषस्य ब्रह्मज्ञानिनः ब्रह्मोपासकस्य निर्गमः एतस्मात् शरीरात् निर्गमः उक्तः। अविदुषाञ्च अन्येषाम् अन्यान्यनाड्या निर्गमः चक्षुषो वा श्रोत्राद्वा मुखाद्वा नाभेर्वा अन्यास्मात् शरीर
अवयवात् निर्गतिः विद्वत्पुरुषस्य च नारायण अनुग्रहेण मूर्धन्यनाड्या निर्गमः। निर्गतः एषः कथं गच्छति? तदूर्ध्वगमनं तस्य किं रात्रौ संभवति उत दिवायां संभवति अथवा रात्रौ दिवायां यदा कदापि संभवति इति संशयः। तदानीं स्पष्टयति रश्म्यनुसारी गतिः। दिवा रात्रिः एवञ्च रात्रौ दिवायाम् इति उभयम् इत्येवं रूपेण नास्ति। रश्म्यनुसारा गतिः। रश्मिः किरणं सूर्यस्य किरणं किरणानुगुणा गतिः कथमित्युपपादयति। तद् ऊर्ध्वगमनं निशि दिवा चेत्युभयत्र दिवायां संभवति निशायां संभवति अथवा उभयत्र संभवति इति त्रिकोटिकः संशयः। किं तावत् प्राप्तम्? यत्रैतदस्माच्छरीरादुत्क्रामत्यथैतैरेव रश्मिभिरूर्ध्वमाक्रमते। स्पष्टं वाक्यं छान्दोग्योपनिषद्वाक्यम्। एतस्माच्छरीरादुत्क्रामति तदानीं एतैरेव रश्मिभिः सूर्यरश्मिभिः ऊर्ध्वम् आक्रमते। ऊर्ध्वगतिः क्रमणम् इत्याकारकं भवति। समुत्क्रान्तस्य जीवस्य भानुरश्मिसम्बन्धेन ऊर्ध्वदेशक्रमणावगम्यते। क्रमणम् ऊर्ध्वदेशक्रमणमवगम्यते। ऊर्ध्वदेशे क्रमणं गतिः भानुरश्मिभिः इति अवगम्यते। स्पष्टम्? यदि भानुरश्मिभिः इत्युच्यते तद् भानुरश्मिः तु दिवायामेव खलु भवति, रात्रौ तु न भवति। अन्यथा भानुरश्मिः अथवा चन्द्रमारश्मिः इति उभयम् इत्येवं रूपेण स्यात्। तदानीमपि क्लेशः अमावास्यायां तु सोऽपि न भवति। अतः रश्मिसम्बन्धस्तु दिवैव सम्भवति न तु रात्रौ। अतः दिवायामेव गतिः विद्वत्पुरुषस्य न तु रात्रौ इत्येवं रूपेण पूर्वपक्षे प्राप्ते उच्यते। रश्म्यनुसारी उत्क्रान्तो विद्वान् रश्मिसम्बन्धादेव ऊर्ध्वं गच्छति इति सत्यम्। स्पष्टम्। रश्मिसम्बन्धादेव गच्छति। रश्म्यनुसारी इत्येव उक्तम्। उत्क्रान्तं उत्क्रान्तस्य रश्मिभिः ऊर्ध्वमाक्रमते इत्युक्तम्। तत्तु दिवा च रात्रौ च सम्भवति। सूर्यः रात्रौ दर्शनयोग्यो न भवति, परन्तु सूर्यरश्मिः नास्ति इति वक्तुं न शक्यते। अस्त्येव। तत् कथं ज्ञायते? निदाघसमयेषु ऊष्मदर्शनेन हेतुना अनुभोक्तुं शक्यते सूर्यरश्मिः अस्ति इति। तर्हि निदाघसमये भवति। शीतऋतुषु शैत्येन पवनेन तेन आच्छादितत्वात् तस्य ऊष्मणः अनुभूतिः न भवति, परन्तु अस्त्येव। अतः वदति रात्रौ अपि अस्ति, सः अत्यन्तं दूरे वर्तते इति कृत्वा दूरगतस्य तस्य सूर्यरश्मेः अनुभूतिः न भवति। ब्रह्माण्डस्थस्य सूर्यस्य
निशि अपि रात्रौ अपि रश्मिसत्वात् हेमंतादि ऋतुषु हिम अभिभवात् तस्य रश्मि अनुभवः निदाघेषु यथा औष्ण्यानुभवेन भवति तथा न भवितुमर्हति। कथं मेघच्छन्ने अह्नि अपि यथा दुर्दिनमिव सूर्यः साक्षात् वर्तते चेदपि दिवायामपि रश्मिः रश्म्यनुभवः औष्ण्यानुभवः न भवति खलु तथा स्पष्टयति। निदाघेषु ऊष्मदर्शनेन हेतुना दूरगतस्य ब्रह्माण्डस्थस्य सूर्यस्य निश्यपि रश्मिसत्वात् हेमंतादौ तु अनुपलम्बः। कुतः? दुर्दिन इव अनुपलम्बः। कुतः? हिमाभिभवात्, हिमेन आच्छादितत्वात्, हिमराशिभिः आच्छादितत्वात् तस्य रश्मिविशेषस्य अनुभूतिः न भवति, उपलम्भः न भवति, उपलब्धिर्नास्ति। अतः दिवा च रात्रौ अपि च रश्म्यनुसारी एव गच्छति एषः ब्रह्मज्ञानी मुमुक्षुः परमपुरुषसाक्षात्कर्ता योऽयं भगवदनुग्रहेण मूर्धन्यनाड्या निष्क्रान्तः। तत्तु समीचीनं, परन्तु प्रमाणवचनं तु निशिगमनं श्रेष्ठं रात्रिगमनं गर्हितम् इत्येवं रूपेण उपपादयति खलु। निशिमृतस्यापि विदुषो रश्मिसम्बन्धेन ब्रह्मप्राप्तिरभिहिता सा न संभवति। निशिमृतस्यापि विदुषः भवता तु उक्ता रश्मि अनुसारी इत्येवं रूपेण रश्मिसम्बन्धेनैव ब्रह्मप्राप्तिः इति, परन्तु सा न संभवति। कुतः? दिवा च शुक्लपक्षश्च उत्तरायणमेव च मुमूर्षतां प्रशस्तानि। ये परं मुमूर्षवः मुमुक्षवः मोक्तुमिच्छवः वर्तन्ते तत्तादृशानां कृते प्रशस्तानि। दिवा शुक्लपक्षः एवञ्च उत्तरायणं। तद् विपरीतं भवति चेत् तत् गर्हितं निन्दितं। तद् विपरीतमिति चेत् रात्रिः कृष्णपक्षः दक्षिणायनं तत्तु गर्हितं निन्दितं। निन्दितसमये गच्छति चेत् सः निन्दितमेव प्राप्नुयात्, उत्कृष्टं न प्राप्नुयात् खलु इति। निशिमरणनिन्दनात् एतत् ब्रह्मप्राप्तिः एतस्य कृते ब्रह्मज्ञानिनः कृते न सम्भवति। निशामरणं भवति चेत् रश्म्यनुसारी गमनं न भवितुमर्हति इति तात्पर्येणैव वदति। रश्मिः अस्ति परन्तु गर्हितसमये गच्छति चेत् न भवेत् खलु। निशामरणनिन्दनात् ब्रह्मप्राप्तिः या अभिहिता सा न संभवति इत्येवं रूपेण पुनः पूर्वपक्षिणः आक्षेपे सति, प्रबल आक्षेपे सति वदति संसारबन्धस्य यावद्विद्या न स्यात् तावद्भावभावित्वात्। संसारबन्धस्य कृते एषः कालः नियमः नास्ति। मुमूर्षुः संसारे तावदेव वर्भवति यावत् एतस्य कृते अविद्या वर्तते, अज्ञानं वर्तते, कर्मसम्बन्धः वर्तते, प्रारब्धकर्मसम्बन्धः वर्तते।
यावद्विद्या संसारबन्धस्य संसारबन्धस्य यावद्विद्या न स्यात् तावद्भावभावित्वात् यावद्विद्या न स्यात् विद्यया अमृतमश्नुते विद्यया प्रारब्धेषु बन्धहेतुषु कर्मसु नाशितेषु यदा च विद्याप्राप्तिः भवति ब्रह्मदर्शनं भवति ब्रह्मसाक्षात्कारः भवति परमपुरुषस्य अनुग्रहः भवति तदनुग्रहेण तेनैव दर्शितेन दिव्यमङ्गलविग्रहेण दर्शनमपि करोति तदानीमेव एतस्य कृते अविद्यायाः विनाशः कर्मसम्बन्धस्य नाशः बन्धहेतुषु कर्मसु नाशितेषु बन्धस्य कृते हेतुभूतं कर्मादिकं निखिलमपि यावता विद्या प्राप्यते तावता विनष्टा भवन्ति नाशितेषु अनुवर्तमानस्य प्रारब्धसम्बन्धस्यापि यावद्देहभावित्वात् परन्तु अनुवर्तमानं किञ्चित् वर्तते खलु इति चेत् तदपि यावत् भवति कियत्पर्यन्तं भवति यावत् देहं भवति तो देहः एव अपगतः तदानीं तु प्रारब्धकर्मनाशः जातः प्रारब्धकर्मनाशोऽपि गतः अविद्या कर्मसम्बन्धः पूर्णरूपेण विनष्टः तर्हि मुक्तः एव भवेत् मोक्षार्थं कर्मसम्बन्धः यावता मोक्षार्थं कर्मसम्बन्धराहित्यमस्ति खलु तदेव अपेक्षितम् कर्मसम्बन्धविगतिः विशृखलितत्वं विनाशः विद्यया भवति ज्ञानेन भवति परमपुरुषसाक्षात्कारेण भवति यावद्देहपर्यन्तमेव विद्या प्राप्ता चेदपि यावद्देहमेव अनुवर्तमानमपि प्रारब्धं भवति यदा च चरमदेहावसानमभूत् जन्मद्वयमस्ति चेत् जन्मद्वयपर्यन्तं भवति जन्मत्रयं चेत् जन्मत्रयपर्यन्तं भवति यतोहि अनुवर्तमानं तत् प्रारब्धकर्म पूर्णं चेत् चरमदेहावसाने तावद्भावित्वात् चरमदेहावसानपर्यन्तमेव तद्भवति तदवसाने प्रारब्धेऽपि नष्टे सति ब्रह्मप्राप्तौ पुनः विघ्नहेतुः न भवति कालादिकं दिवा रात्रिः कृष्णपक्षः एवञ्च दक्षिणायनम् इत्यादिकं प्रतिबन्धरूपं न भवत्येव तदेव उक्तं कुत्र तस्य तावदेव यावत् चिरं न विमोक्ष्ये तादृशमनुवर्तमानं प्रारब्धकर्म अपि यदा नष्टं भवति तदानीं झटित्येव एषः विमुक्तः भवति तदनन्तरं पुनः उत्तरायणस्य कृते निरीक्षणम् एवञ्च शुक्लपक्षस्य कृते निरीक्षणम् इत्यादिकं तु रात्रि अस्ति समयः अस्ति यतः दिवायाः निरीक्षणम् इत्यादिकं तु न भवत्येव अन्यथा चिरं शब्दस्य व्यर्थत्वापत्तिः यावच्चिरं तावन्न विमोक्ष्य इत्येव खलु वदति अतः दिवा शुक्लपक्षः एवञ्च उत्तरायणम् इत्यादि कालनियमादिकं तु मुमुर्षूणां कृते न भवितुमर्हति तर्हि निशानिन्दा इत्यादिकमस्ति खलु चेत् अज्ञपुरुषविषया
ये परम अज्ञानिनः वर्तन्ते ज्ञानिनां कृते एषः नियमः न भवति ये परम अज्ञाः वर्तन्ते तत्तादृशानां कृते तत् दिवामरणम् उत्तरायणम् इत्यादिकम् अपेक्षितं भवति अन्यथा तेषां कृते उत्तमा गतिः नास्ति इत्येवं रूपेण वक्तुं शक्यते ज्ञानिनां कृते तु यावद्देहावसानमेव दिवा च शुक्लपक्षश्च उत्तरायणमेव च मुमूरुषुतां प्रशस्तानि इत्यादि तु अज्ञपुरुषविषयमेव ब्रह्मज्ञानिविषयकं नास्ति इति तात्पर्यम् तेषां कृते तु प्रारब्धदेह अवसाने झटित्येव तदानीमेव तादृशी उत्तमा गतिः अर्चिरादिगतिः अर्चिरादिगत्या ब्रह्मप्राप्तिः यतोहि ते अत्र ब्रह्मसमष्टुते इत्याकारकस्थितौ वर्तन्ते अत्रैव मुक्तसदृशाः एव वर्तन्ते कर्मसम्बन्धः एव नास्ति इव भवन्ति केवलं शरीरसम्बन्धः अस्ति अनुवर्तमानं किञ्चित् प्रारब्धं कर्म वर्तते तदेव अनुभोक्तव्यं तद्भवति चेत् झटित्येव तत् कदाचित् शरीरान्तरमपि अवाप्य प्रारब्धकर्म भोक्तव्यमिति भवति तर्हि तावत्पर्यन्तं निरीक्षणं भवति तदर्थमेव ते योगभ्रष्टरूपेण अपि जायन्ते अतः योगभ्रष्टजीविनः इत्यादिरूपेण उच्यन्ते तेषां कृते तावदेव तत् किञ्चित् कालं यावत् कालं तद् भोक्तव्यं तावत् भुक्त्वा झटित्येव तस्मात् निर्गताः भवन्ति मोक्षलोकमेव प्राप्नुवन्ति एतद् विद्वद्विषयकम् कालनियमादिकं यत् किमपि आगतं मुमूर्षुतां प्रशस्तानि इत्यादिकं तत्तु अज्ञपुरुषविषयकमेव अतः निश्यपि मृतस्य विदुषः ब्रह्मप्राप्तौ न विरोधः विद्वान् कदाचित् निशि एव मृतः ओ निशि मरणमभूत् खलु अतः एतस्य कृते कदाचित् न स्यात् मोक्षः इत्येवं रूपेण न चिन्तनीयं ब्रह्मज्ञानी चेत् तत्कृते निशिमृतस्यापि मोक्षावाप्तिः अस्त्येव अतश्च अयनेपि दक्षिणे अयने मरणं भवति चेदपि तत्कृते क्लेशो नास्ति अत एव उक्तबन्धहेत्वभावादेव अत एव उक्तबन्धहे एक तकार अधिकं वर्तते उक्तबन्धहेत्वभावादेव उक्तहेतुबन्धः नास्त्येव तत्कृते उक्तबन्धहेत्वभावादेव बन्धस्य कृते कारणभूतं यद् वर्तते प्रारब्धकर्मादिकं तन्नास्ति अतः दक्षिणायने अपि तत्कृते मरणं भवितुमर्हति तादृशस्य कृतेपि विदुषः ब्रह्मप्राप्तिः अस्त्येव तस्य तावदेव चिरं यावन्न विमोक्ष्ये इत्याकारकस्य तत्तादृशस्य उपनिषद्वाक्यस्य तावत् प्राधान्यम् अतः तदनुगुणमेव अन्यवाक्यादिकं निखिलमपि अन्वयपुरस्सरम् अवगन्तव्यम् अन्यथा तस्य तावदेव चिरं यावन्निव न विमोक्ष्ये इत्याकारकस्य वाक्यस्य वैयर्थ्यापत्तिः इदानीं एतस्यापि वैयर्थ्यन्नास्ति एवञ्च दिवा च शुक्लपक्षश्च इत्यादि नियमवाक्यस्यापि कालनियमवाक्यस्यापि वैयर्थ्यन्नास्ति तत्तु अज्ञपुरुषविषयकम् एतत्तु विद्वत्पुरुषविषयकम् अतः दक्षिणायने मरणं भवति चेदपि
न क्लेशः। निशि नेति चेन्न सम्बन्धस्य यावद्देहभावित्वात् तदेव दर्शयति श्रुतिरपि। सम्बन्धः शरीरसम्बन्धः नाम संसारसम्बन्धः यावद्देहभावी एव। अतः मुमुक्षुतां कृते क्लेशो नास्ति। मुमुक्षवः अथवा ब्रह्मज्ञानिनां कृते मोक्षो क्लेशो नास्ति। ये परं मोक्तुमिच्छवः वर्तन्ते तत्तादृशाः अज्ञाः वर्तन्ते तेषां कृते तु एषः कालनियमः। अतः ब्रह्मज्ञानिनः कदाचित् दक्षिणायने मरणं प्राप्नुवन्ति चेदपि क्लेशो नास्ति, तेषां कृते मोक्षः अस्त्येव। सम्बन्धस्य यावद्देहभावित्वात्। योगिनः प्रतिस्मर्यते स्मार्ते चैते। परन्तु योगिनां विषये पुनरावृत्तिः अपुनरावृत्तिः तत्कृते कालविशेषः एव हेतुत्वेन रूपेण उच्यते खलु। ये परम् विशेषे गच्छन्ति योगिनः तेषां कृते पुनरावृत्तिः, ये परं तत्कालविशेषे गच्छन्ति तेषां कृते अपुनरावृत्तिः योगिनां कृते इति खलु वदति। स्मृतिरपि साक्षात् भगवान् कृष्णः एव खलु उपदिशति श्रीमद्भगवद्गीतायां। यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः। योगिनः आवृत्तिम् अनावृत्तिम् उभयमपि उपपादयन्ति। योगिनः प्रयाता यान्ति तत्तादृशं कालम् अहं वक्ष्यामि भरतर्षभ इति सम्बोधनपुरस्सरम् उपपादयति। योगिनः प्रयाता यान्ति आवृत्तिं यान्ति अनावृत्तिं यान्ति। यत्र काले प्रयाताः ते आवृत्तिं यान्ति, यत्र काले प्रयाताः ते योगिनः अनावृत्तिं यान्ति। तत्तादृशं कालं तत्त्वत्कृते अहं वक्ष्यामि इति प्रतिज्ञाय उपपादयति खलु। कोऽयं कालः अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम्। तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः ब्रह्मविदो जनाः तत्काले गच्छन्ति ते तत्र प्रयाताः एते जनाः ब्रह्म गच्छन्ति। एतस्मिन् काले ब्रह्मविदः एव गच्छन्ति, अतः ब्रह्मविदः एतस्मिन् काले ब्रह्म गच्छन्ति, परमपुरुषं प्राप्नुवन्ति। कस्मिन् काले? तत्र काले शुक्लपक्षः उत्तरायण षण्मासाः अहः कालः अग्निकालः ज्योतिस्समयः नक्षत्रादिकं धूमः रात्रिः तथा कृष्णः षण्मासा दक्षिणायनं तत्र प्रयाताः चान्द्रमसं ज्योतिः अग्निर्ज्योतिः चान्द्रमसं ज्योतिः तत्र तु प्राप्य योगी निवर्तते, प्रत्यावर्तनं करोति। एते गति द्वे शाश्वते मते शुक्लगति शुक्लकृष्णगति शुक्लकृष्णे गति नाम शुक्लगतिः कृष्णगतिः इत्येवं रूपेण गतिद्वयम्। शुक्लगतिः ब्रह्मविद्गतिः कृष्णगतिः अब्रह्मविद्गतिः। योगी एव परमपुरुषसम्बन्धः अस्ति, परन्तु तत्र गच्छति चेत् प्रत्यायाति, तत्र गच्छति चेत्
शाश्वतो भवति। एकया गत्या आवृत्तिं यान्ति, अन्यया गत्या अनावृत्तिं यान्ति ये ते योगिनः। एकया अनावृत्तिं यान्ति, अन्यया साः ते योगिनः, सः योगी पुनः आवर्तते। अतः अविद्वद्विषया निशा दक्षिणायन निंदा, दक्षिणायनादि निंदा इति यदुक्तं तदयुक्तम् इति शंक्यते। अविद्वद्विषया अज्ञपुरुषविषया इत्युक्तं खलु निशादिगमनम् इत्याकारकं, तन्न भवति। ब्रह्मविदो जनः इत्येवं रूपेण स्पष्टं वाक्यं वर्तते। अतः विद्वद्विषयं शुक्लगतिः, अविद्वद्विषया कृष्णगतिः इति खलु स्वीकर्तव्यम्। पूर्वं कथमपि समाधानमुक्तम् अज्ञपुरुषविषया सा इति। अज्ञपुरुषविषया सा निन्दा इति यदुक्तं तत् नोपपद्यते। स्मृतौ स्पष्टरूपेण भगवता श्रीकृष्णेनैव एवम् उपपादितत्वात् इति अत्यन्तप्रबल आक्षेपे सति उपपादयति। इति चेत् तत्रोत्तरयति विदुषाम् अर्चिरादिगतिः तद्विपरीतान्येषामिति योगिनो योगयुक्तान् प्रति योगाङ्गतया प्रतिदिनं स्मार्ते स्मृतिविषयभूते स्मर्तव्ये देवयानपितृयानाख्येयेते गति इति स्मर्यते। योगिनां कृते प्रत्यहं स्मरणार्थम् उक्ता एषा गतिः। योगिनः प्रति स्मर्यते, स्मृत्युक्ते ये ते गति। एतद्गतिद्वयमपि ये परं योगिनः वर्तन्ते तैः प्रत्यहम् अनुसन्धातव्यम्। योगयुक्तान् प्रति योगांगत्वेन रूपेण संस्मरणार्थं सः श्रीकृष्णः उपदिशति। प्रतिदिनं स्मार्ते स्मृतिविषयभूते स्मर्तव्ये देवयानपितृयानाख्ये गति इति स्मर्यते। यत्र काले त्वनावृत्तिम् इत्यादिना यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः इति आरम्भः खलु। प्रयातायान्ति तं कालं वक्ष्यामि भरतऋषभ। एतत् योगिभिः मार्गद्वयमपि प्रत्यहम् अनुसन्धातव्यम् इति तदा तेषाम् अनुसन्धानार्थम् उच्यमानक्रमः एषः। आपका ब्रह्मज्ञानियों का गति विषय का अनुसंधान हर दिन कैसे होनी चाहिए, इस विषय के लिए भगवान श्री कृष्ण ने उपदेश किया है। प्रतिस्मृति ही अनुसंधानम एतेषाम् एवं भवेत्। गतिद्वयं वर्तते, एषा उत्तमा गतिः, एषा अवरा गतिः इति एतद्विषयक अनुचिन्तनं तेषां योगिनां कृते सततरूपेण भवेत्, अनुसन्धानं भवेत्। तत्तादृशस्य अनुसन्धानस्य आधारेण एते गतिद्वयस्य उपदेशादिकं, गतिद्वयस्य अनुसन्धानादिकं, गतिद्वयस्य स्पष्टप्रतिपत्त्यादिकं प्राप्नुयुः। तदर्थम्
परन्तु एतेषां ब्रह्मज्ञानिनां संसारसम्बन्धः यावत् देहावसानम् इत्येतत्तु स्पष्टम्। स च देहावसानविशेषः यदा प्रारब्धकर्म पूर्णता याति तदानीं देहम् अवसितं भवति। तद् रात्रौ अपि भवितुमर्हति, दिवायामपि भवितुमर्हति, दक्षिणायने अपि भवितुमर्हति, उत्तरायणे अपि भवितुमर्हति, शुक्लपक्षे अपि भवितुमर्हति, कृष्णपक्षे अपि भवितुमर्हति। एतादृश निरीक्षणादिकं कृत्वा एव देहावसानं भवेदिति तु नास्त्येव। यद्यपि महायोगी भीष्माचार्यः तादृशं निरीक्षणमपि कृत्वा गन्तुं शक्नोति एषः इत्याकारकमपि दर्शितवान्। हठयोगविशेषः सः। परन्तु ब्रह्मज्ञानिनां कृते सर्वेषां कृते तत्तादृश हठयोगादीनाम् अवसरः नास्ति, निरीक्षा नास्ति, अपेक्षा नास्ति। एते योगिनः अखण्ड भगवत्परायणाः प्राप्त भगवत् सम्बन्धाः एते त्वरायां वर्तन्ते। यदा प्रारब्धकर्म अनुवर्तमानमपि प्रारब्धकर्म विनष्टं भवति तदानीं झटित्येव प्राप्नुवन्ति। तस्य तावदेव चिरं यावन्न विमोक्ष्ये। प्रपन्नाः एक परमैकान्ति प्रपन्नाः इमे ब्रह्मज्ञानिनः। तत्तादृशानां कृते एतादृशं कालनिरीक्षणादिकं नियमरूपं सर्वथा भवितुमेव नार्हति। अत एव विदुषः प्रतिमरणकालविशेषः स्मर्यते। विदुषः प्रति मरणकालविशेषः स्मर्यते। नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन। एतत् सर्वमपि ज्ञात्वा तदनुगुणत्वेन रूपेणैव योगी कश्चित् मुह्यति इत्येवं रूपेण नास्ति। अतः सर्वेषु कालेषु योगयुक्तो भव। उत्तरायणे एव योगयुक्तो भव, शुक्लपक्षे एव योगयुक्तो भव इत्येवं रूपेण न। योगिनः एतस्य निर्गमनमित्याकारकं यदा कदापि भवितुमर्हति। अतः नैते श्रुति पार्थ इत्येवं रूपेण वक्तव्यम् आपतितं। स च उपसंहारे भवति। तदनुगुणत्वेन रूपेण अनुसन्धानप्रक्रियायाः संस्मरणं कुर्मः चेत् तदानीम् एतद् ज्ञायते। अग्निर्ज्योतिर्धूमो रात्रिः इति श्लोकयोः देवयान पितृयान गति प्रत्यभिज्ञानाच्च। एवञ्च देवयानः एवं देवयानम् एवञ्च पितृयानम् इत्येवं रूपेण मार्गद्वयं वर्तते। धूम्रमार्गः अर्चिर्मार्गः इति। तन्मार्गद्वयस्य अनुसन्धानार्थं प्रत्यभिज्ञानार्थम् उपपादनम् एतत्। एतत् मार्गद्वयप्रतिसन्धानम् एतेषां योगिनां कृते अपि भवेत्। अतः तत् प्रत्यभिज्ञानमेव अत्र
उपपादनम्। अतः तन्मार्गेण गच्छति चेदेव प्राप्नोति, अन्यथा न प्राप्नोति इत्येवं रूपेण नियमयितुम् उक्तः नियमः नास्ति अयम्। नियमः एक एव, तस्य तावदेव चिरं यावन्न विमोक्ष्ये अथ सम्पत्स्ये। अन्यथा एषः भक्तः प्रपन्नः, एकान्ती प्रपन्नः भक्तः, परमैकान्ती प्रपन्नः भक्तः, आर्तः परमैकान्ती प्रपन्नः भक्तः एषः अखण्ड भगवत्परायणः। तत्तादृशस्य कृते तु निरीक्षणमेव न सम्भवति, सः निरीक्षितुं न शक्नोति। यदा बन्धविमोकः तदानीं झटित्येव तमधिगच्छति, तमवाप्नोति। परमपुरुषस्य तस्य पूर्णपुरुषोत्तमस्य नित्यसेवायां पूर्णरूपेण स्वां समर्प्य तत्र लीनो भवति। यतोहि तद्विना अन्यत् किमपि स्वामपि स्वात्मानमपि चिन्तयितुम् अशक्तः अयम्। कालादिनिरीक्षणं कुत्र कर्तुं शक्नोति? अतः पूर्वाचार्याः सर्वेपि पूर्णरूपेण अनुसन्धानादिकं विहाय सिद्धान्तवचनादिकम् इदम् अस्मत्कृते अनुगृह्णन्ति। यतोहि अन्यथा प्रबलपूर्वपक्षः अयं, यत्र काले त्वनावर्तिं मावर्तिं चैव योगिनः इत्यादिरूपेण उपपाद्यमानम्। तेन तु स्पष्टरूपेण भवति तद् उत्तरायणे गच्छामः चेदेव मोक्षः, अन्यथा न इति। परन्तु तस्य तावदेव चिरं यावन्न विमोक्ष्य इत्याकारकस्य वचनस्य भावार्थम् अन्तर्गर्भितम् उत्तमम् अर्थम् अनुसन्धातुं प्रवृत्तामहे चेत् तदानीमेव ज्ञायते अयं भक्तः प्रपन्नः एकान्ती एवञ्च परमैकान्ती आर्तः अयं भक्तः। सः कथं वा निरीक्षणार्थं स्वाम् अत्रैव संसारमण्डले, यतोहि संसारमण्डलमित्याकारकं तु तत्कृते अग्निरिव, न शक्नोत्येव अत्र सः अवस्थातुं। कथमपि इतः निर्गन्तुमेव मार्गान्वेषणं कुर्वन् भवति। तत्तादृशः अयं केवलं स्वकीयप्रारब्धकर्म क्षयपर्यन्तमेव निरीक्षितुं शक्तः। चरमदेहावसानपर्यन्तमेव, तदानीं झटित्येव सः तमधिगच्छति। अतः उत्तरायण दक्षिणायनादि नियमादिकं तु तत्कृते कथमपि अवरोधरूपं प्रतिबन्धकरूपं तु न भवत्येव। अतः तत्सर्वम् एतस्य कृते प्रतिबन्धकं नास्ति इत्येतत् स्पष्टरूपेण अवगमयितुम् उपनिषद्वाक्यगतं साररूपम् अर्थतत्त्वम् अस्मत्कृते रहस्यभूतम् उपदेष्टुमेव व्यासमहर्षयः ते विष्णोः नारायणस्य अवताररूपेणैव समागत्य समाधानादिकम् अस्मत्कृते अयच्छन्। तत्तादृशमिदमधिकरणं रश्म्यधिकरणम् एकम् अन्यतमं। रश्म्यनुसारी निशिनेति चेन्न सम्बन्धस्य यावद्देहभावित्वाद् दर्शयति च
अतश्चायनेऽपि दक्षिणे योगिनः प्रतिस्मर्यते स्मार्ते चैते इति सूत्रचतुष्टयात्मकम् इदम् अन्तिमं द्वितीयपादस्य अन्तिमम् अष्टमम् अधिकरणं सम्पूर्णम् इति शुद्धैकान्तधर्मप्रवर्तक श्रीसहजानन्दस्वाम्युपासक अग्रगण्यमुक्तानन्दस्वामि विरचितेः व्यासाभिप्रायबोधके द्वैपायनीय शारीरकसूत्रभाष्यरत्ने चतुर्थस्याध्यायस्य द्वितीयः पादः। श्रीमते रामानुजाय नमः। श्रीमते श्रीस्वामिनारायणाय नमः। अथ चतुर्थस्याध्यायस्य तृतीयः पादः। अर्चिराद्यधिकरणम् अर्चिरादिना तत्प्रथितेः इति अग्रिमं सूत्रं तत् अग्रिमे वर्गे आलोकयामः। जय श्री स्वामिनारायण।